मतिरिह गुणसक्ता बंधकृते श्वसक्ता त्वमृदकृतु वरुन्धे भक्ति योगस्तु शक्ति महदनुगमलभ्या भक्तिरेवात्र साध्या कपिल तनुरिति त्वं देवभूत्यैन गाति प्रकृति महदहंकाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुष पञ्चविंश इति विदित विभागो मुच्यते सौ प्रकृत्या कपिल तनुरिति त्वं देवभूत्यैन गाति प्रकृतिगत गुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेया कपिल तनुरिति त्वं देवभूत्यैन गाति विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेदानुवेलं कपिलतनुरिति त्वं देवभूत्यैन गाति मम गुणगणलीला वर्णनैकीर्तनादे मयि सुरसरिदोघ प्रख्य चित्तानुवृत्ति भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन गाति अहह बहुलहिंसा संचिदार्थै कुटुम्बं प्रतिदिनमनुपुष्णं स्त्रीजितो बाललाडे विशतिः गृहसक्तो यातनामय्यभक्त कपिलतनुरिति त्वं देवहूत्यैन गाति युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगणितबोध पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवभूत्यैन गाति पितृसुरगणयाजी धार्मिको यो गृहस्थ स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म तु दक्पदार्थं कपिलतनुरिति त्वं देवभूत्यैन गाति इति सुविदित वेद्यां देवा हे देवभूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घये विमलमतिरधासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्या परमा किमु बहूक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्री वदसि खलु दृढं त्वं तदु विधूयामयान्मे गुरुपवनपुरेश त्वयि उपाधत्स्वभक्तिम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गो